हस्ते ध्याये ओम ध्याये सकल सर्व कल्याण सर्वेषां प्राणरूपां परमसुखमयी पावनेन पापहन्त्रे देवानां मानवानां परगमनवरे सेवनीया सखा संसारं पालयन्ते परिपरिसहना दिव्यरूपा परम्या दिव्यरूपा परम्या यज्ञधर्मेण ध्याये ज्ञानं स्वाङ्गले समर्पयामि निवेदयामि नमस्करोमि नमो नमः। यज्ञधर्मे नमः। एततः गोअङ्गपजनमपद्यात् गोसुखमय ब्रह्माविष्णुभ्यां नमः। गोसुखमय ब्रह्माविष्णुभ्यां नमः। शृङ्गाग्रे सर्वदेवताभ्यो नमः। शिरमध्ये महादेवाय नमः। ललाटमे बुद्धये नमः। नासामंस सन्मुखाय नमः। नासापुटे कमलशकराभ्यां नमः। कर्णय अश्वकुमाराभ्यां नमः। नेत्रय शशिभास्कराभ्यां नमः। दन्तेषु सर्ववाय नमः। जिह्वाय करुणाय नमः। संचारे सरस्वते नमः। वट्टय हंसपक्षाभ्यां नमः। ओष्ठय सन्ध्याद्रयाय नमः। हृदय इन्द्राय नमः। गलकर्करे वृक्षभ्यो नमः। उरसे साधुभ्यो नमः। जंघय धर्माय नमः। पुरमध्ये गन्धर्वेभ्यो नमः। पुराग्रसे पन्नगभ्यो नमः। पुरवसे अप्सरागणेभ्यो नमः। पुष्पे चारुसरुद्रेभ्यो नमः। सर्वसर्वेषु वसुभ्यो नमः। शोणितटे पितृभ्यो नमः। उच्चे सोमाय नमः। अधोगत्रेषु द्वादशादितेभ्यो नमः। केशेषु सूर्यरश्मिभ्यो नमः। गोमूत्रे गङ्गाय नमः। गोमये यमुनाय नमः। क्षीरे सरस्वते नमः। पद्मे नर्मदाय नमः। घृते गन्धाय नमः। रोमसे त्रैकसवनगभ्यो नमः। उदरे पृथिव्ये नमः। स्तनेषु सप्तभ्यो सागरेभ्यो नमः। सर्वशरीरे कामधेनवे नमः। यज्ञधनवे नमः। यज्ञधनवे नमः। स्थापयामि सकलमन्त्रात्मदे गन्धं नमः। पुष्पाणि रसद धूपस्वाहा दीपस्वाहा धूपदीपं नर्मदेः आचमनीयं सदा पुरगणैवेद्यम्। ॐ भूर्भुवः स्वः। यज्ञधनवे नमः।